नमस्कार दोस्तों, ये मंत्र विजय वसंत महाराज जी ने बताया हुआ है। ये अतिशय दुर्लभ मंत्र है। इससे हर पीड़ा तकलीफ दूर हो जाती है, दुख का निवारण हो जाता है। इसे बस आपको 3 बार सुनना है। आप इस मंत्र को पूरी श्रद्धापूर्वक सुने, इससे अधिक लाभ होगा। ये अतिशय दुर्लभ हनुमान जी के मंत्र है। इसे आप पूरे दिन लगातार दिन सुनना है। जितने दिन आप सुनोगे उतने दिन आप पर हनुमान जी की कृपा बरसेगी और आपकी सभी मनोकामनाएं भी पूर्ण होंगी। बस आपको ये मंत्र फोन पर चला देना है और आपका काम करते हुए सुन लेना है। ऑफिस घर काम करते हुए सुने तो भी चलेगा, अगर आप इसे श्रद्धापूर्वक पूरा सुने। यदि अगर आप इस चैनल पर नए हैं तो बेल आइकॉन की घंटी दबाइए। इससे जो भी हम मंत्र भेजेंगे वो सबसे पहले आपके पास आ जाएंगे। चलो तो लाइक करें, शेयर करें, सब्सक्राइब करें। ओम ऐं श्रीं रां ह्रीं रूं रः फ्रीं रः स्रौं रः स्फ्रीं रः स्रौं। ओम नमो भगवते प्रकट पराक्रम आक्रांत दिग्मंडल यशोभितान धवलीकृत जगत्त्रितय वज्रदेह ज्वलदग्नि सूर्यकोटि समप्रभ तनुरूह रुद्रावतार लंकापुरी दहन उदधि लंघन दशग्रीव शिर कृतांतक सीता आश्वासन वायुसुत अंजनी गर्भ संभूत श्री राम लक्ष्मणानंदकर कपिसैन्य प्राकार सुग्रीव शक्य कारण बाली निर्वहण कारण द्रोण पर्वतोत्पाटन अशोक वन विदारण अक्षय कुमार कछेदन वनरक्षाकर समूह विभंजन ब्रह्मास्त्र ब्रह्म शक्ति ग्रसन लक्ष्मण शक्ति भेद निवारण शल्य विशल्यौषधि समानयन बालोदित भानुमंडल ग्रसन मेघनाद होम विध्वंसन इंद्रजिद्वद कारण सीता रक्षक राक्षस संग विधारण कुंभकर्णादिवद परायण श्री राम भक्ति तत्पर समुद्र व्योम द्रुमलंघन महासामर्थ्य महातेज पुंज विराजमान स्वामी वचन संपादित अर्जुन संयुग सहाय कुमार ब्रह्मचारिण गंभीर शब्दोदय दक्षिणा सामार्तंड मेरु पर्वत पीठिकार्चन सकल मंत्रागमाचार्य मम सर्वग्रह विनाशन सर्वज्वरोच्चाटन सर्व विष विनाशन सर्व आपत्ति निवारण सर्व दुष्टादि निर्वहन सर्व व्याघ्रादि भय निवारण सर्व शत्रु उच्छेदन मम परस्य च त्रिभुवन पुंस्त्री नपुंसात्मक सर्व जीव जातं वशय वशय मम शाकाकारकं संपादय संपादय नाना नामधेयान् सर्वराज्ञ सपरिवारान् मम सेवकान् कुरु कुरु मम सर्व अस्त्र शस्त्र विषानि विध्वंसय विध्वंसय राम ह्रीं रूं हा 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 ये ही who स्रों रः स्प्रें रः स्रों स्क्रें रः स्प्रें मम शत्रून् हन हन परबलानि परसैन्यानि शोभय शोभय मम सर्व कार्य जातं साधय साधय सर्व दुष्ट जन मुखानि कीलय कीलय गे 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 हा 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 हुं फट् स्वाहा। ओम ऐं श्रीं रां ह्रीं रूं रः फ्रीं रः स्रौं रः स्फ्रीं रः स्रौं। ओम नमो भगवते प्रकट पराक्रम आक्रांत दिग्मंडल यशोभितान धवलीकृत जगत्त्रितय वज्रदेह ज्वलदग्नि सूर्यकोटि समप्रभ तनुरूह रुद्रावतार लंकापुरी दहन उदधि लंघन दशग्रीव शिर कृतांतक सीता आश्वासन वायुसुत अंजनी गर्भ संभूत श्री राम लक्ष्मणानंदकर कपिसैन्य प्राकार सुग्रीव शक्य कारण बाली निर्वहण कारण द्रोण पर्वतोत्पाटन अशोक वन विदारण अक्षय कुमार कछेदन वनरक्षाकर समूह विभंजन ब्रह्मास्त्र ब्रह्म शक्ति ग्रसन लक्ष्मण शक्ति भेद निवारण शल्य विशल्यौषधि समानयन बालोदित भानुमंडल ग्रसन मेघनाद होम विध्वंसन इंद्रजिद्वद कारण सीता रक्षक राक्षस संग विधारण कुंभकर्णादिवद परायण श्री राम भक्ति तत्पर समुद्र व्योम द्रुमलंघन महासामर्थ्य महातेज पुंज विराजमान स्वामी वचन संपादित अर्जुन संयुग सहाय कुमार ब्रह्मचारिण गंभीर शब्दोदय दक्षिणा सामार्तंड मेरु पर्वत पीठिकार्चन सकल मंत्रागमाचार्य मम सर्वग्रह विनाशन सर्व ज्वरोच्चाटन सर्व विष विनाशन सर्व आपत्ति निवारण सर्व दुष्टादि निर्वहन सर्व व्याघ्रादि भय निवारण सर्व शत्रु उच्छेदन मम परस्य च त्रिभुवन पुंस्त्री नपुंसात्मक सर्व जीवजातं वशय वशय मम शाकाकारकं संपादय संपादय नाना नामधेयान् सर्वराज्ञ सपरिवारान् मम सेवकान् कुरु कुरु मम सर्व अस्त्र शस्त्र विषानि विध्वंसय विध्वंसय राम ह्रीं रूं हा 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 येहि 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 हु स्रों रः स्प्रें रः स्रों स्क्रें रः स्प्रें मम शत्रून् हन हन परबलानि परसैन्यानि शोभय शोभय मम सर्व कार्य जातं साधय साधय सर्व दुष्ट जन मुखानि कीलय कीलय गे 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 हा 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 हुं फट् स्वाहा। ॐ ऐं श्रीं रां ह्रीं रूं रः फ्रें रः स्रौं रः स्फ्रें रः स्रौं ॐ नमो भगवते प्रकट पराक्रम आक्रांत दिग्मंडल यशोभितान धवलीकृत जगत्त्रितय वज्रदेह ज्वलदग्नि सूर्यकोटि समप्रभ तनुरूह रुद्रावतार लंकापुरी दहन उदधि लंघन दशग्रीव शिरकृतांतक सीता आश्वासन वायुसुत अंजनी गर्भ संभूत श्री राम लक्ष्मणानंदकर कपिसैन्य प्राकार सुग्रीव शक्य कारण बाली निर्वहण कारण द्रोण पर्वतोत्पाटन अशोक वन विदारण अक्षय कुमारक छेदन वनरक्षाकर समूह विभंजन ब्रह्मास्त्र ब्रह्म शक्ति ग्रसन लक्ष्मण शक्ति भेद निवारण शल्य विशल्यौषधि समानयन बालोदित भानुमंडल ग्रसन मेघनाद होम विध्वंसन इंद्रजिद्वध कारण सीता रक्षक राक्षस संग विधारण कुंभकर्णादिवध परायण श्री राम भक्ति तत्पर समुद्र व्योम द्रुमलंघन महासामर्थ्य महातेज पुंज विराजमान स्वामी वचन संपादित अर्जुन संयुग सहाय कुमार ब्रह्मचारिण गंभीर शब्दोदय दक्षिणासा मार्तंड मेरु पर्वत पीठिकार्चन सकल मंत्रागमाचार्य मम सर्वग्रह विनाशन सर्व ज्वरोच्चाटन सर्व विष विनाशन सर्व आपत्ति निवारण सर्व दुष्टादि निर्वहन सर्व व्याघ्रादि भय निवारण सर्व शत्रु उच्छेदन मम परस्य च त्रिभुवन पुंस्त्री नपुंसात्मक सर्व जीवजातं वशय वशय मम शाकाकारकं संपादय संपादय नाना नामधेयान् सर्वराज्ञ सपरिवारान् मम सेवकान् कुरु कुरु मम सर्व अस्त्र शस्त्र विषानि विध्वंसय विध्वंसय राम ह्रीं रूं हा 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 येहि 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 हु स्रों रः स्प्रें रः स्रों स्क्रें रः स्प्रें मम शत्रून् हन हन परबलानि परसैन्यानि शोभय शोभय मम सर्व कार्य जातं साधय साधय सर्व दुष्ट जन मुखानि कीलय कीलय गे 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 हा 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 हुं फट् स्वाहा। बोलो हनुमान जी महाराज।